अस्य श्रीरामरक्षास्तोत्र मन्त्रस्य बुधकौशिक ऋषि श्री सीताराम चन्द्रो देवता अनुष्टुप छन्द सीता शक्तिः श्रीमद्हनुमानकिलकं श्री सीतारामचन्द्र प्रीत्यर्थे जपे विनियोग। अथ ध्यानम्। ध्यायोदाजानुबाहुं धृतशरधनुष बद्धदपद्मासनस्थं पितं वासे वसान नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामां कारुढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डलरामचन्द्रम्। स्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरभ एकैकामक्षरं पूषा महापातकानाशकम् ध्यात्वा नीलोपत्लश्याम रामं राजविलोचनं जानकी लक्ष्मणोपत जटामुकुटमण्डितं शाशीतुणधनुर्बाणपाणि नक्तं चरातकं स्वालीलया जगत्रातुमा विभूर्तमजं विभुं रामारक्षं पठे प्रागः पापघ्नि सर्वकामदाम शिरोमेघराघवं पातु भालं दशरात्मज कौसल्येया दृशो पातु विश्वामित्रप्रिये श्रुति घ्राणं पातु माख पातु मुखसौमित्रवत्सलम् जिह्वां वित्तानिधि पातु कण्ठ भरद्वन्दितः स्कन्धौ दिव्यायुध पातु भजो मग्नेशकार्मुख करौ सीतपति पातु हृदय जामद्गन्याजित मध्यं पातु खरध्वसि नाभिजाम्बवदाश्रय सुग्रीवेश कटी पातु साकीयनि हनुप्रभु उरु रघुमत पातु कुल विनाशकृत जानुनी सेतु कृत्पातु जंघे दशमुखानन्तक पादौ विभीषणाश्रितः पातु रामोखित बपु एतां रामबलोपेतां रक्षाये सुकृति पठेत सचिरायु सुखी पुत्री विजयी भवेत। पाताल भतलव्योम चारिणश्छद मचारिण न दुष्टुमपि शक्तास्ते रक्षित रामनाममि रामेत रामभद्रेति रामचन्द्रेति वास्मरण नरो न लिप्यते पापो भक्तिमुक्तिं च विद्यति। जगज्जैत्रैकमन्त्रेण रामनान्माभिरक्षितं यः कण्ठधारयेतस्य करस्था सर्वसिद्धये। वज्रपञ्जरनामेन्दः रामकवचं स्मरित अव्याहताग सर्वत्र लभते जय मङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर। तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकोशिक। आरामकल्पवृक्षाणां विरामः सकलाप्रदाम्। अभिरामः स्त्रीलोकानां राम श्रीमानसन् प्रभु। तरुण्यैरूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षौ चिरकृष्णजिनाम्बरौ। फलमूलसिनौ दान्तौ तापसो ब्रह्मचारिणौ। पुत्रौ दशरथस्यैतौ भातरो रामलक्ष्मण। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां। रक्षकुलनिहन्तारौ त्रायितानौ रघुतमौ। आतसज्जधनुषा विस्पृशा वक्षया शुभनिषङ्गसङ्गिनौ। रक्षणाय मम रामलक्ष्मण वग्रतपन्थि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणो धरो युवा। गच्छन मनोरथस्माक रामः पातु सलक्ष्मण। रामो दाशरथे शूरो लक्ष्मणानुचरो बली। काकुतस्य पुरुषपूर्ण कौशल्याय रघुतमा। वेदान्तवेदयो यज्ञेश पराणः पुरुषोत्तम। जानकी वल्लभ श्रीमानः प्रमये पराक्रमा। इत्येतानि जपे नित्यं मद्भक्त श्रद्धयान्वित। अश्वमेधाधिकं पुण्यं सत्रां तो निति न संचय। रामदुर्वादलक्षायं पद्माक्षपितवाससं। स्तुवन्ति नामभिद्रौवैर्ण्यं ते संसारिणो नर। रामालक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं। काकुतस्थ करुणार्णं गुणनिधि विप्रप्रियधार्मिकं। राजेन्द्रं सत्यसङ्घदशरथनाथं श्यामलं शान्तमूर्तिमा। वन्दे लोकभिराम रघुकुलतिलकं राघवं रावणरिमा। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम रघुनन्दन राम राम। श्रीराम भरताग्रज राम राम। श्रीराम रणकर्कश राम राम। श्रीराम शरणभव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि। श्रीरामचन्द्रो वचसा गृह्णामि। श्रीरामचन्द्रचरणौ शिरसा नमामि। श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मात्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्र। सर्वस्व मे रामचन्द्रो दयालु न्यायं जाने। नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतोर्यस्य तं वन्दे रघुनन्दनं लोकाभिराम रणरङ्गधीर राजीवे नेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरतं श्रीरामचन्द्रशरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां हृष्टम्। वातात्मज वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुञ्जन्त राम रामेति मधुरमधुराक्षरम् अरह्य कविताशाखां वन्दे वाल्मीकिकिङ्गलम्। अपदामहर्तारं दातार सर्वसम्पदां लोकाभिराम श्रीरागं भूयो भूयो नामस्यहम्। भर्जनं भावि जनार्भर्जना सुखसम्पदां तर्जनं यमदूतानः राम रामेति गर्जनम्। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणाभितः निशाचरचं रामाय तस्मै नमः। रामन्नास्ति परायणं परतन्त्र रामस्य दासोऽस्म्यहम्। रामोचितलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम ततुल्य राम नाम वरानने। ॐ श्री बुध कौशिक विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। अस्य श्रीरामरक्षास्तोत्र मन्त्रस्य बुधकौशिक ऋषि श्री सीताराम चन्द्रो देवता अनुष्टुप छन्द सीता शक्तिः श्रीमद्हनुमानकिलकं श्री सीतारामचन्द्र प्रीत्यर्थे जपे विनियोग। अथ ध्यानम्। ध्यायोदाजानुबाहुं धृतशरधनुष बद्धपद्मासनस्थं पितं वासे वसान नवकमलदल स्पर्धिनेत्रं प्रसन्नं वामां कारुढः सीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डलरामचन्द्रम्। स्तोत्रम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरभ एकैकामक्षरं पूषा महापातकानाशकम्। ध्यात्वा नीलोपत्लश्यामरामं राजविलोचनं जानकी लक्ष्मणोपत जटामुकुटमण्डितं। शाशीतुणधनुर्बाणपाणि नक्तं चरातकम्। स्वालीलया जगत्रातुमा विभूर्तमजं विभुं रामारक्षं पठे प्रागः पापघ्नि सर्वकामदाम। शिरो मेघराघवं पातु भालं दशरात्मज। कौसल्येया दृशो पातु विश्वामित्रप्रिये श्रुति। घ्राणं पातु माख पातु मुखसौमित्रवत्सलम्। जिह्वां वित्तानिधि पातु कण्ठ भरद्वन्दितः। स्कन्धौ दिव्यायुध पातु भजो मग्नेशकार्मुख। करौ सीतपति पातु हृदय जामद्गन्याजित। मध्यं पातु खरध्वसि नाभिजाम्बवदाश्रय। सुग्रीवेश कटी पातु साकीयनि हनुप्रभु। उरु रघुमत पातु कुल विनाशकृत। जानुनी सेतु कृत्पातु जङ्घे दशमुखानन्तक। पादौ विभीषणाश्रितः पातु रामोखितवपु। एतां रामबलोपेतां रक्षाये सुकृति पठेत्। सचिरायु सुखी पुत्री विजयी भवेत्। पाताल भतलव्योम चारिणश्छद मचारिण। न दुष्टुमपि शक्तास्ते रक्षित रामनाममि। रामेत रामभद्रेति रामचन्द्रेति वा स्मरण। नरो न लिप्यते पापो भक्तिमुक्तिं च विद्यति। जगज्जैत्रैकमन्त्रेण रामनान्माभिरक्षितं। यः कण्ठधारयेतस्य करस्था सर्वसिद्धये। वज्रपञ्जरनामेन्दः रामकवचं स्मरित। अव्याहताग सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर। तथा लिखितवान् प्रातः प्रबुद्धधो बुद्धकोशिक। आरामकल्पवृक्षाणां विरामः सकलाप्रदाम्। अभिरामः स्त्रीलोकानां राम श्रीमानसन् प्रभु। तरुण्यैरूपसम्पन्नौ सुकुमारो महाबलौ। पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ। फलमूलसिनौ दान्तौ तापसो ब्रह्मचारिणौ। पुत्रौ दशरथस्यैतौ भातरो रामलक्ष्मण। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां। रक्षकुलनिहन्तारौ त्रायितानौ रघुतमौ। आतसज्जधनुषा विस्पृशा वक्षया शुभनिषङ्गसङ्गिनौ। रक्षणाय मम रामलक्ष्मण वग्रतपन्थि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणो धरो युवा। गच्छन मनोरथस्माक रामः पातु सलक्ष्मण। रामो दाशरथे शूरो लक्ष्मणानुचरो बली। काकुतस्य पुरुषपूर्ण कौशल्याय रघुतमा। वेदान्तवेदयो यज्ञेश पराणः पुरुषोत्तम। जानकी वल्लभ श्रीमानः प्रमये पराक्रमा। इत्येतानि जपे नित्यं मद्भक्त श्रद्धयान्वित। अश्वमेधाधिकं पुण्यं सत्रान्तो नीति न संचय। रामदुर्वादलक्षायं पद्माक्षपितवाससं स्तुवन्ति नामभिद्रवैर्ण्य ते संसारिणो नर। रामालक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुतस्थ करुणार्णं गुणनिधि विप्रप्रियधार्मिकं राजेन्द्रं सत्यसङ्घदशरथनाथं श्यामलं शान्तमूर्तिमा। वन्दे लोकभिराम रघुकुलतिलकं राघवं रावणरिमा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः। श्रीराम रघुनंदन राम राम श्रीराम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम शरण भव राम राम। श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्रो वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये। माता रामो मात्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्र सर्वस्वमे रामचन्द्रो दयालु न्यायं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतोर्यस्य तं वन्दे रघुनन्दनं लोकाभिराम रणरङ्गधीर राजीवे नेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरतं श्रीरामचन्द्रशरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां हृष्टं वातात्मज वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कुञ्जन्त राम रामेति मधुरमधुराक्षरम् अरह्य कविताशाखां वन्दे वाल्मीकिकिङ्गलम्। अपदामहर्तारं दातार सर्वसम्पदां लोकाभिराम श्रीरागं भूयो भूयो नामस्यहम्। भर्जनं भावि जनार्भर्जना सुखसम्पदां तर्जनं यमदूतानः राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणाभितः निशाचरचम् रामाय तस्मै नमः। रामन्नास्ति परायणं परतन्त्र रामस्य दासोऽस्म्यहम्। रामोचितलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम ततुल्य राम नाम वरानने। ॐ श्री बुध कौशिक विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।